ने निर्भक्षत्री श्यामत् श्यामसमीहनः यज्ञयज्ञो महेज्यश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वभशो व्यापी नैकाध्वानैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मकृद्धर्मी सरसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्धोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमपुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्कथां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिर्नन्तात्मा महोदधिशयोऽङ्कः अजो महार्हस्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्याक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दस्तुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधस्वङ्गोर्जितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्कृत्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामसामदः सामनिर्वाणम्भेषजम् विशक् संन्यासकृच्छमः शान्तो निष्ठाशान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टकुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः श्रीदाशीष श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः निजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः कुहीर्न सर्वतश्चक्षुरनीशाश्वतः स्थिरः भूषयो भूषणो भूतिर्वशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा
केशवक्केशि हा हरिः कामदेव कामपालक कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकस्वकक्तिं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनङ्गदी वीरः विषमशुञ्जो भृताशीलचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतं वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदागजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्भेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतं तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को राजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यः पावनो निलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापहः न्यग्रोधो धुम्भरो स्वाथश्चारुरन्ध्रशूदनः सहस्रार्चि सप्तजीव सप्तैः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुबृहत्कृशस्थूलो गुणभिर्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगीशः सर्वकामदः
Ashrama Shramana Hakshama Supano Vaivahanaha Danur Dharo Dharur Vedo Dando Damita Damaha Aparajita Sarvasoho Niyamta Niyamo Yamaha Satvavan Satvika Satya Satya Dharma Parayanaha Abhipraya Priyalhorha Priyakrit Priti Vardhanaha Vihaya Sagatir Jyotir Suruchir Bhutabhug Vibhuhu Ravir Virochana Surya Savitara Vilochanaha Anamto Hutabhug Bhokta Sukhado Naitrado Grajaha Amir Vinnasa Marshi Loka Vishtana Madhutaham Chanat Chanat Tanatama Kapila Kapira